नमस्कार. विज्ञान धर्म विश्व मंडळातर्फे शिवमहिम्न स्तोत्र प्रसारित होत आहे. श्री गणेशाय नमः. श्री पुष्पदंत उवाच. महिम्नः पारन्ते परमविदुषो यज्ञसदृशे सुतिर्ब्रह्मादीनामपि तदवसन्नास्त्वयैरः अथा वाचः सर्वस्वमतिपरिणामावधिगृह्णन् ममाप्येष स्तोत्रे हरनिरपवादः परिकरः. अतीतः पन्थानन्तवच महिमा वाङ्मनसयोर्तद्व्यावृत्यायै चकितमभिधत्ते श्रुतिरपि. स कस्य स्तोतव्यः कतिविधगुणः कस्य विषयः पदे त्वरवाचीने पतति न मनः कस्य न वचः. मधुस्फीता वाचः परममृतं निर्मितवतास्तव ब्रह्मन् किं वागपि सुरगुरोर्विस्मयपदं. मम त्वेतां वाणीं गुणकथनपुण्येन भवतः पुनामीत्यर्थेऽस्मिन् पुरमथनबुद्धिर्व्यवसिता. तवैश्वर्यं यत्तज्जगदुदयरक्षा प्रलयकृत् त्रयी वस्तु व्यस्तं तिसृषु गुणभिन्नासु तनुषु. अभव्यानामस्मिन् वरदरमणीयां रमणीं विहन्तुं व्याक्रोशीं विदधतैहैके जडधियः. किमिह किङ्कायः स खलु किमुपायस्त्रिभुवनं किमाधारो धाता सृजति किमुपादान इति च. अतर्क्यैश्वर्ये त्वयि यवनसरदुस्थो हतधियः कुतर्कोऽयं कांश्चिन्मुखरयति मोहाय जगतः. अजन्मानो लोकाः किमवयवन्तोऽपि जगताम् अधिष्ठातारं किं भवविधिरनादृत्य भवति. अनीशो वा कुर्याद्भुवनजनने कः परिकरो यतो मन्दा स्वां प्रत्यमरवरसंशेरत इमे. त्रयी साङ्ख्यं योगः पशुपतिमतं वैष्णवमिति प्रभिन्ने प्रस्थाने परमिदमदः स्पथ्यमिति च. ऋषीणां वैचित्र्याद्भुजकुटिलनानापथजुषां नृणामेको गम्यस्वमसि पयसामर्णव इव. महोक्षखट्वाङ्गं परशुरजिनं भस्मफणिनः कपालं चेत्ति यत्तव वरदतन्त्रोपकरणं. सुरास्तान्तां रिद्धिं दधति तु भवद्भ्रूप्रणीतां न हि स्वात्मा रामं विषयमृगतृष्णा भ्रमयति. ध्रुवं कश्चित् सर्वं सकलमपरस्त्वद्ध्रुवमिदं परो द्रव्याद्रव्ये जगति गदति व्यस्तविषये. समस्तेऽप्येतस्मिन् पुरमथनतैर्विस्मित इव. स्तुवैर्जिह्रेमि त्वान्न खलु ननुधृष्टां खरतां. तवैश्वर्यं यत्नाद् यदुपरि विरिञ्चिर्हरिरधः परिच्छेतुं याता वनलमनलस्कन्दवपुषः. ततो भक्तिश्रद्धा भरगुरुणगुणद्भ्यां गिरिशयत् स्वयं तस्थेताभ्यां तव किमिनुवृत्तिर्न फलति. अयत्नादापाद्यत्रिभुवनमवैरव्यतिकरं दशास्यो यद्बाहून भृतर्णकण्डूपरवशान् शिरः पद्मश्रेणीरतिचरणाम्भोरुहबलेः. श्रियायास्त्वद्भक्ते श्रीपुरहरविस्फूर्जितमिदम् अमुष्यत्तत्सेवा समधिगतसारं भुजवनं. बलात् कैलासेऽपि त्वदधिवसतौ विक्रमयतः अलभ्या पातालेऽप्यलसचलिताङ्गुष्ठशिरसि प्रतिष्ठा त्वय्यासि ध्रुवमुपचितो मुह्यति खलः. यद्रुद्धिं सुप्त्राम्नो वरद परमोच्चैरपि सतीम् अधश्चक्रेमाणः परिजनविधेयस्त्रिभुवनः. न तच्चित्रं तस्मिन् वरिवसितरि त्वच्चरणयोः
न कस्याप्युन्नत्यै भवति शिरसस्त्वय्यवनतिः अकाण्डब्रह्माण्डक्षयचकितदेवासुरकृपा विधेयस्यासेद्यस्त्रिनयनविशंसंहृतवतः सकलमाशः कण्ठे तव न कुरुते न श्रियमहो विकारोऽपि श्लाघ्यो भुवनभयभङ्गौ व्यसनिनः असिद्धार्था नैव क्वचिदपि सदेवासुरनरे निवर्तन्ते नित्यं जगति जैनो यस्य विशिखाः स पश्यन्नीशत्वाम् इतरसुरसाधारणमभूत् स्मरस्मर्तव्यात्मा न हि व शिशुपथ्यः परिभवः महीपादाघातात् व्रजति सहसा पदं विष्णोर्भ्राम्यद्भुजपरिघर्गुणग्रहगणम् मुहूर्द्यौर्दौस्थ्यं ताडिततटा जगद्रक्षायै त्वं नटसि ननु वामैव विभूता यद्व्यापी तारागणगुणितफेनोद्गमरुचिः प्रवाहो वारायः पृषतलघुदृष्टः शिरसि ते जगद्वीपाकारं जलधिवलयन्ते न कृतमि जनेनैवोन्नेयन् धृतमहिमदिव्यं तव वपुः रथः क्षोणीयन्ता शतधृतिरगेन्द्रो धनुरथो रथाङ्गे चन्द्रार्कौ रथचरणपाणिश्शर इति दिदक्षोऽस्तेकोऽयं त्रिपुरत्रिणमाडम्बरविधिः विधेयैः क्रीडन्त्यो न खलु परतन्त्राः प्रबुधियः हरिस्ते साहस्रं कमलबलिमाधाय पदयोर्यदेको नेतस्मिन् निजमुदहरन्नेत्रकमलं गतो भक्त्युद्रेकः परिणतिमसौ चक्रवपुषा त्रयाणां रक्षायै त्रिपुरहर जागरति जगतां क्रतौ सुप्ते जाग्रत्वमसि फलयोगे क्रतुमतां क्व कर्म प्रध्वस्तं फलति पुरुषाराधनमृते अतस्त्वां सम्प्रेक्ष्य क्रतुषु फलदानप्रतिभुवं श्रुतौ श्रद्धां बद्ध्वा दृढपरिकरः कर्मसु जनः क्रियादक्षो दक्षः क्रतुपरिरधीशस्तनुभृतां ऋषीणाम् आर्तवीज्यं शरणदसदस्याः सुरगणाः क्रतुभ्रेषस्त्वत्तः क्रतुफलविधानव्यसनिनो ध्रुवं कर्तुश्रद्धा विधुरमभिचाराय हि मखाः प्रजानाथन्नाथप्रसभमभिकं स्वान् दुहितरं गतं रोहिद्भूतां रिरमयुषमृष्यस्य वपुषा धनुष्पाणेर्यातं दिवमपि सपत्राकृतममुं रसन्तन्तेऽद्यापि त्यजति न मृगौ व्याधरवसः स्वलावण्या शंसा धृतधनुषमह्नाय तृणवत् पुरः पृष्ठं दृष्ट्वा पुरमथनपुष्पायुधमपि यदि स्त्रैणं देवी यमनिरतदेहार्धघटनात् अवैतित्वा मद्धा बत वरदमुग्धा युवतयः श्मशानेष्वा क्रीडा स्मरहरपिशाचाः सहचराः चिताभस्मालेपः स्रगपि नृकरोटी परिकरः अमङ्गल्यं शीलं तव भवतु नामैवमखिलं तथापि स्मर्तॄणां वरद परमं मङ्गलमसे मनः प्रत्यक्षित्ते सविधमवधायात्तमरुतः प्रहृष्यद्रोमाणः प्रमदसलिलोत्सङ्गितदृशः यदाल्लोक्याह्लादन् हृद इव निमज्जामृतमये दधत्यं तस्तत्त्वं किमपि यमिनस्तत् किल भवान् त्वमर्कस्त्वं सोमस्त्वमसि पवनस्त्वं हुतवहस्त्वमापस्त्वं व्योम त्वमुधरणिरात्मा त्वमिति च परिच्छिन्नामेवं त्वयि परिणता बिभ्रतु गिरं न विद्मस्तत्तत्त्वं वयमिह तु यत्त्वन्न भवसे त्रयीं तिस्रो वृष्टिस्त्रिभुवनमथो त्रीनपि सुरान् अकाराद्यैवर्णैस्त्रिभिरभिदधत्तीर्न विकृति तुरीयन्ते धामत् ध्वनिभिरवरुन्धानमणुभिः समस्तं व्यस्तं त्वं शरणदगृणात्योमिति पदं भवः शर्वो रुद्रः पशुपतिरथोग्रः सह महांस् तथा भीमेशानाविति यदभिधानाष्टकमिदम्
अमुष्मिन् प्रत्येकं प्रविचरति देवश्रुतिरपि प्रियायास्मै धाम्ने प्रविहितनमस्योऽस्मि भवते। नमो नेदिष्ठाय प्रियदवदविष्ठाय च नमो नमः क्षोधिष्ठाय स्मरहरमहिष्ठाय च नमः नमो वर्षिष्ठाय त्रिनयनयविष्ठाय च नमो नमः सर्वस्मै ते तदिदमिति शर्वाय च नमः। बहुरलजसे विश्वोत्पत्तौ भवाय नमो नमः परबलतमसे तत्संहारे हराय नमो नमः जनसुखकृते सत्त्वोद्रिक्तौ मृडाय नमो नमः प्रमहसि पदे निस्त्रे गुण्ये शिवाय नमो नमः कृशपरिणतिचेतः क्लेशवशं क्वचेदं क्वच तव गुणसीमोल्लङ्घिनी शश्वदृद्धिः इति चकितममन्दीकृत्य मां भक्तिराधात् वरदचरणयोस्ते वाक्यपुष्पोपहारम् असितगिरिसमं स्यात् कज्जलं सिन्धुपात्रे सुरतरुवरशाखा लेखनी पत्रमूर्वी लिखति यदि गृहीत्वा शारदा सर्वकालं तदपि तव गुणानामीशपारन्नयाति असुरसुरमुनीन्द्रैरर्चितस्येन्दुमौलेर्ग्रथितगुणमहिम्नो निर्गुणस्येश्वरस्य सकलगणवरिष्ठः पुष्पदन्ताभिधानो ऋषिरम् अलगुरुत्तैः स्तोत्रमेतच्चकार अहरहर नवद्यन्धूर्जटैः स्तोत्रमेतत् पठति परमभक्त्या शुद्धचित्तः पुमान्यः स भवति शिवलोके रुद्रतुल्यस्तथात्र प्रचुरतरधनायुः पुत्रवान् कीर्तिमांश्च महेशान्नापरो देवो महिम्नो नापरा स्तुतिः अघोरान्नापरो मन्त्रो नास्ति तत्त्वं गुरोः पदम् दीक्षादानन्तपस्तीर्थै ज्ञानैयादाधिका क्रियाः महिम्नस्तव पाठस्य कलान्नार्हन्ति षोडशीं कुसुमदशननामा सर्वगन्धर्वराजः शिशुशशिधरमौलेर्देवदेवस्य दासः स गुरुनिजमहिम्नो भ्रष्ट एवास्य रोषात् स्तवनमिदमकार्षे दिव्यदिव्यं महिम्नः सुरवरमुनिपूज्यं स्वर्गमोक्षैकहेतुं पठति यदि मनुष्यः प्राञ्जलिर्नान्यचेताः व्रजति शिवसमीपं किन्नरैः स्तूयमानः स्तवनम् इदम् अमोघं पुष्पदन्तप्रणीतम् आसमाप्तमिदं स्तोत्रं पुण्यं गन्धर्वभाषितम् अनौपम्यं मनोहारि शिवमीश्वरवर्णनम् इत्येषा वाङ्मयी पूजा श्रीमच्छङ्करपादयोः अर्पिता तेन देवेश प्रीयतां मे सदा शिवः तव तत्त्वं न जानामि कीदृशोऽसि महेश्वर यादृशोऽसि महादेव तादृशाय नमो नमः एककालं द्विकालं वा त्रिकालं यः पठे नरः सर्वपापविनिर्मुक्तः शिवलोके महीयते श्रीपुष्पदन्तमुखपङ्कजनिर्गतेन स्तोत्रेण किलिविषहरेण हरप्रियेण कण्ठस्थितेन पठितेन समाहितेन सुप्रीणितो भवति भूतपतिर्महेशः इति श्रीपुष्पदन्तविरचितं श्रीशिवमहिम्नस्तोत्रं सम्पूर्णं श्रीसाम्ब सदाशिवार्पणमस्तु शुभं भवतु।